सर्वेभ्यः नमो नमः। सुप्रभातं च। अद्य भरतमुनेः नाट्यशास्त्रस्य पूर्वरङ्गविधानं नाम पञ्चमाध्यायस्य शिष्टभागं शृणुमः। नवगुर्वक्षराण्यादौ षड्लघूनि गुरुत्रयं शुष्कावकृष्टा तु भवेत् कला ह्यष्टौ प्रमाणतः। दिग्ले दिग्ले छण्डुं छण्डुं जम्बुकवलितकते तेजाः कृत्वा शुष्कावकृष्टां तु यथावद्विजसत्तमाः। तत्र श्लोकं पठेदेकं गम्भीरस्वरसंयुतं देवस्तोत्रं पुरस्कृत्य यस्य पूजा प्रवर्तते। राज्ञो वा यत्र भक्तिः स्यात् अथवा ब्राह्मणस्तवं गदित्वा जर्जरश्लोकं रङ्गद्वारे च यत्स्मृतं पठेदन्यं पुनः श्लोकं जर्जरस्य प्रकाशकं। जर्जरं नमयित्वा तु ततश्चारिं प्रयोजयेत्। पारिपार्श्विकयोश्च स्यात् पश्चिमेनापसर्पणम्। अड्डिता चात्र कर्तव्या ध्रुवा मध्यलयान्विता चतुर्भिः सन्निपातैश्च चतुरस्रा प्रमाणतः। आद्यमन्त्यं चतुर्थं च पञ्चमं च तथा गुरु। पङ्क्त्यां ह्रस्वानि शेषाणि साज्ञेया त्वड्डिता बुधैः। अस्याः प्रयोगं वक्ष्यामि यथा पूर्वं महेश्वरः स होमया क्रीडितवान् नानाभावविचेष्टितैः। कृत्वा वहित्थं स्थानं तु वामं चाधोमुखं भुजं चतुरश्रमुरः कार्यम् अञ्जितश्चापि मस्तकः। नाभिप्रदेशे विन्यस्य जर्जरं च तुलाधृतं वामपल्लवहस्तेन पदैस्तालन्दरस्थितैः गच्छेत् पञ्चपदीं चैव सविलासाङ्गचेष्टितैः। वामवेधस्तु कर्तव्यो विक्षेपो दक्षिणस्य च शृङ्गाररससंयुक्तां पठेदार्यां विचक्षणः। चारी श्लोकं गदित्वा तु कृत्वा च परिवर्तनं तैरेव च पदैः कार्यं पश्चिमेनापसर्पणं। पारिपार्श्विकहस्ते तु न्यस्य जर्जरमुत्तमं महाचारीं ततश्चैव प्रयुञ्जीत यथाविधि। चतुरश्रा ध्रुवा तत्र तथा द्रुतलयान्विता चतुर्भिः सन्निपातैश्च कला ह्यष्टौ प्रमाणतः। आद्यं चतुर्थमन्त्यं च सप्तमं दशमं गुरु। लघुशेषं ध्रुवा योगे त्रैष्टुभे चरणे यथा। पादतलाहति पातितशैलं क्षोभितभूतसमग्रसमुद्रं ताण्डवनृत्तमिदं प्रलयान्ते पादु जगत्सुखदायि हरस्य। भाण्डोन्मुखेन कर्तव्यं पादविक्षेपणं ततः सूजीं कृत्वा पुनः कुर्यात् विक्षेपपरिवर्तनम्। अतिक्रान्तैः सललितैः पादैर्द्रुतलयान्वितैः त्रितालान्तरमुत्क्षिप्तैर्गच्छेत् पञ्चपदीं ततः। तत्रापि वामवेधस्तु विक्षेपो दक्षिणस्य च तैरेव च पदैः कार्यं प्राङ्मुखेनापसर्पणम्। पुनः पदानि त्रीण्येव गच्छेत् प्राङ्मुख एव तु। ततश्च वामवेधः स्यात् विक्षेपो दक्षिणस्य च ततो रौद्ररसश्लोकं पादसंहरणं पठेत्। तस्यान्ते तु त्रिपद्याथ व्याहरेत् पारिपार्श्विकौ। तयोरागमने कार्यं गानं नर्कुडगं बुधैः तथा च भारती भेदे
त्रिगतं सम्प्रयोजयेत् विदूषकश्चेदपदां सूत्रधारस्मितावहाम् असम्बन्धकथाप्रायं कुर्यात् कथनिकां ततः वितण्डां गण्डसंयुक्तां नाळिकां च प्रयोजयेत् कस्तिष्ठति जितं केनेत्यादिकाव्यप्ररूपिणीं पारिपार्श्विकसञ्जल्पो विदूषकविदूषितः स्थापितः सूत्रधारेण त्रिगतं सम्प्रयुज्यते प्रयोजना च कर्तव्या सिद्धेनोपनिमन्त्रणा रङ्गसिद्धौ पुनः कार्यं काव्यवस्तु निरूपणं सर्वमेव विधिं कृत्वा सूचीवेधकृतैरथ पादैरनाविद्धगतैर्निष्क्रामेयुः समं त्रयः एवमेष प्रयोक्तव्यः पूर्वरङ्गो यथाविधि चतुरश्रो द्विजश्रेष्ठा त्रिस्रं चापि निबोधत अयमेव प्रयोगः स्यात् अङ्गान्येतानि चैव हि तालप्रमाणं संक्षिप्तं केवलं तु विशेषकृत् शम्या तु द्विकलाकार्या तालो ह्येककलस्तथा पुनश्चैककला शम्या सन्निपातः कलाद्वयम् अनेन हि प्रमाणेन कलाताललयान्वितः कर्तव्यः पूर्वरङ्गस्तु त्रिस्रोऽप्युत्थापनादिकः आद्यं चतुर्थं दशमम् अष्टमं नैधनं गुरु यस्यास्तु जागते पादे सा त्रिस्रोत्थापनी ध्रुवा वाद्यं गतिप्रजारश्च ध्रुवा तालस्तथैव च संक्षिप्तान्येव कार्याणि त्रिस्रनृत्तप्रवेदिभिः वाद्यगीतप्रमाणेन कुर्यादङ्गविचेष्टितं विस्तीर्णम् अथ संक्षिप्तं प्रमाणं च विनिर्मितम् हस्तपादप्रचारस्तु द्विकलः परिकीर्तितः चतुरश्रे परावर्ते पादास्युः षोडशैव तु त्रिश्रे द्वादश पादास्तु भवन्ति करपादयोः एतत् प्रमाणं विज्ञेयम् उभयोः पूर्वरङ्गयोः केवलं परिवर्ते तु गमने त्रिपदी भवेत् द्विग्वन्दने पञ्चपदी चतुरश्रे विधीयते आचार्यबुद्ध्या कर्तव्यस्त्रिस्रस्तालप्रमाणतः तस्मान्न लक्षणं प्रोक्तं पुनरुक्तं भवेत्यतः एवमेष प्रयोक्तव्यः पूर्वरङ्गो द्विजोत्तमाः त्रिस्रश्च चतुरस्रश्च शुद्धो भारत्युपाश्रयः एवं तावदयं शुद्धः पूर्वरङ्गो मयोदितः चित्रत्वमस्य वक्ष्यामि यथा कार्यं प्रयोक्तृभिः वृत्ते ह्युत्थापने विप्र कृते च परिवर्तने चतुर्थकारतत्ताभिः सुमनोभिरलङ्कृते उदात्तगानैर्गन्धर्वैः परिगीते प्रमाणतः देवदुन्दुभयश्चैव निनदेयुर्भृशं ततः शुद्धा कुसुममालाभर्विकिरेयुः समन्ततः अङ्गहारैश्च देव्यस्ता उपनृत्येयुरग्रतः यस्ताण्डवविधिप्रोक्तो नृत्ये पिण्डी समन्वितः रेचकैरङ्गहारैश्च न्यासापन्याससंयुतः नाम्दीपदानां मध्ये तु एकैकस्मिन् पृथक् पृथक् प्रयोक्तव्यो बुधैः सम्यक् चित्रभावम् अभीप्सुभिः एवं कृत्वा यथा न्यायं शुद्धं चित्रं प्रयत्नतः ततः परं प्रयुञ्जीत नाटकं लक्षणान्वितं ततस्त्वन्तर्हिता सर्वा भावेयुर्दिव्ययोषितः निष्क्रान्तासु च सर्वासु नर्तकीषु ततः परम् पूर्वरङ्गे प्रयोक्तव्यम् अङ्गजातमतः परम् एवं शुद्धो भवेत् चित्रः पूर्वरङ्गो विधानतः कार्यो नातिप्रसङ्गोऽत्र नृत्तगीतविधिं प्रति
गीते नृत्ये च वाद्ये च प्रवृत्तेदि प्रसङ्गता। खेदो भवेत् प्रयोक्तॄणां प्रेक्षकाणां तथैव च खिन्नानां रसभावेषु स्पष्टता नोपजायते। ततः शेषप्रयोगस्तु न रागजनको भवेत् लक्षणेन विना बाह्य लक्षणाद् विस्तृतं भवेत् लोकशास्त्रानुसारेण तस्मान्नाट्यं प्रवर्तते। त्रिश्रं वा चतुरश्रं वा शुद्धं चित्रमथापि वा प्रयुज्य रङ्गान् निष्क्रामेत् सूत्रधारः सहानुगः। देवपार्थिवरङ्गाणामाशीर्वचनसंयुतां कविर्नाम गुणोपेतां वस्तुपक्षेपरूपिकां लघुवर्णपदोपेतां वृत्तेश्चित्रैरलङ्कृताम् अन्तर्यवनिका संस्थः कुर्यादाश्रावणं ततः। आश्रावणावसाने च नान्दीं कृत्वा ससूत्रभृत् पुनः प्रविश्य रङ्गं तु कुर्यात् प्रस्तावनां ततः। प्रयुज्य विधिनैवं तु पूर्वरङ्गं प्रयोगतः स्थापकः प्रविशेत् तत्र सूत्रधारगुणाकृतिः। स्थानं तु वैष्णवं कृत्वा सौष्ठवाङ्गपुरस्कृतं प्रविश्य रङ्गं तैरेव सूत्रधारपदैर्व्रजेत्। स्थापकस्य प्रवेशे तु कर्तव्यार्थनुगा ध्रुवा त्रिश्रावा चतुरश्रावा तज्ञैर्मध्यलयान्विता। कुर्यादनन्तरं चारिं देवब्राह्मणशंसिनीं सुवाक्यमधुरैः श्लोकैर्नानाताललयान्वितैः प्रसाद्य रङ्गं विधिवत् कवेर्नाम च कीर्तयेत्। प्रस्तावनां ततः कुर्यात् काव्यप्रख्यापनाश्रयाम् उत्खात्यगादिकर्तव्यं काव्योपक्षेपणाश्रयं। दिव्ये दिव्याश्रयो भूत्वा मानुषे मानुषाश्रयाः दिव्यमानुषसंयोगे दिव्यो वा मानुषोऽपि वा मुखबीजानुसदृशं नानामार्गसमाश्रयम्। नानाविधैरुपक्षेपैः काव्योपक्षेपणं भवेत्। प्रस्ताव्यवं तु निष्क्रामेत् काव्यप्रस्तावकस्ततः। एवमेष प्रयोक्तव्यः पूर्वरङ्गो यथाविधि। य इमं पूर्वरङ्गं तु विधिनैव प्रयोजयेत् नाशुभं प्राप्नुयात् किञ्चित् स्वर्गलोकं च गच्छति। यश्चैनं विधिमुत्सृज्य यथेष्टं सम्प्रयोजयेत् प्राप्नोत्यपजयं घोरं तिर्यग्योनिं च गच्छति। न तथाग्निः प्रदहति प्रभञ्जनसमीरितः यथा ह्यपप्रयोगस्तु प्रयुक्तो दहति क्षणात्। इत्येषो वन्ति पाञ्चाल दाक्षिणात्यान्ध्रमागधैः कर्तव्यः पूर्वरङ्गस्तु द्विप्रमाणविनिर्मितः। एष वः कथितो विप्राः पूर्वरङ्गाश्रितो विधिः। भूयः किं कथ्यतां सम्यक् नाट्यवेदविधिं प्रति। पुनश्चित्रे तथा मिश्रे शुद्धे चैव ब्रहीम्यहम्। यथा योज्या ध्रुवाः पञ्च तथा वक्ष्यामि तत्त्वदाः। आदावुत्थापनी कार्या परिवर्ता तथा भवेत्। अवकृष्टाड्डिता चैव विक्षिप्ता चैव पञ्चमी। एवं पञ्चध्रुवाज्ञेया उपोहनसमन्विताः कर्तव्यास्तु प्रयत्नेन पूर्वरङ्गे प्रयोक्तृभिः।
अतः परं प्रवक्ष्यामि उपोहनविधिक्रियाम् उत्थापनस्याष्टकलं परिवर्तस्य षट्कलम् अवकृष्टे पुनः कार्यं कलाभिः पञ्चभिद्युतम् ध्रुवायामड्डितायां च चतुष्कलमथापि च क्षिप्तायां चैव विज्ञेयं कलात्रयसमन्वितम् एवं ह्युपोहनानां तु प्रमाणं समुदाहृतम् गुरुलाघवसंयुक्तं कलातालसमन्वितं पूर्वरङ्गे सदा ज्ञेयं चित्रमार्गे ह्युपोहनम् चित्रे चैत्राः कला ज्ञेया मिश्रे वार्तिकमाश्रिताः शुद्धे दक्षिणमार्गेण प्रयोक्तव्याः प्रयोक्तृभिः चदश्रोगीतयः कार्या मागधी ह्यर्थमागधी सम्भाविता तथा चैव पृथुला च प्रकीर्तिता मागधी त्वथ कर्तव्या पृथवा त्वर्थमागधी पूर्वरङ्गे भवेत् चित्रे चित्रमार्गसमाश्रिता यदा मिश्रस्तु योक्तव्यः पूर्वरङ्गो भवेदिह मिश्रे सम्भाविता कार्या तदा वार्तिकमाश्रिता शुद्धे च पृथुला कार्या दक्षिणं मार्गमाश्रिता अतः परं प्रवक्ष्यामि गुरुलाघवतः क्रियाम् उपोहनक्रियायां तु यथा योज्यं प्रयोक्तृभिः दिग्ले दिग्ले पुनः कार्यम् अन्धे छन्दं तथा बुधैः मध्ये लघ्वक्षराणि स्युः षोडशैव तु नित्यशः एवं ह्युपोहनं कृत्वा ततो वस्तु समाचरेत् उद्धापन्याः प्रयोगेऽस्मिन् कलाकालसमन्वितम् अक्षराणां कलायास्तु गुरुलाघवमेव च पूर्वं तु कथितं यस्मात् तस्मान्नाभिहितं भवेत् देवं विभुं त्रिभुवनाधिपतिं कैलासपर्वतगुहाभिरतं शैलेन्द्रराजतनयादयितं मूर्ध्ना नतोऽस्मि पुनराशकरम् एवमुद्धापनी कार्या पूर्वरङ्गप्रयोक्तृभिः अतोऽन्यत्परिवर्ताय लक्षणं संविधीयते अस्यास्तु पोहनं कार्यं षट्कलं परिसङ्ख्यया आदौ दिग्ले द्विरुक्तस्तु अन्धे छन्दं तथा भवेत् मध्ये लक्ष्वक्षराण्येव द्वादशैव प्रयोजयेत् वस्तुनोऽत्र प्रवक्ष्यामि गुरुलघ्वाक्षरक्रमम् द्वौ चादौ च चतुर्थं च अष्टमं दशमं तथा चतुर्दशं पञ्चदशं पादे गुर्वक्षराणि तु साध्रुवा परिवर्ताख्या त्रिलया त्रियतिस्तथा परिवर्तास्तु चत्वारः पाणयस्त्रय एव च चतुर्भिः सन्निपातैस्तु द्वाविंशतिकलान्विता पूर्वरङ्गे प्रयोक्तव्यः परिवर्तः प्रयोक्तृभिः चन्द्रार्धभूषणजडं परं वृषभकेतुं कैलासपर्वतनिवासिनं सुरवरिष्ठं शैलाधिराजतनया प्रियं प्रमथनाथं मूर्ध्ना नतोऽस्मि तु पुरान्तकं भुवनयोनिम् अवकृष्टामिदानीं तु कथ्यमानां निबोधत
अस्यास्तूपोहनं कार्यं कलाभिः पञ्जभिर्युतं दिग्ले दिग्ले पुनश्चान्ते छन्दोमस्य प्रयोजयेत् अष्टावेव हि कार्याणि मध्ये लघ्वक्षराणि तु तृतीयं चैव षष्ठं च नवमेकादशे तथा पादे पञ्चदशं चैव षोडशं च भवेत् गुरुः अष्टषड्विगुणैः पादे अवकृष्टा विधुर्बुधाः चतुर्भिः सन्निपातैश्च पाणिभिस्त्रिभिरेव च वरदं सगणं त्रिपुरान्तकं वृषभकेतुं गजचर्मपडं विषमेक्षणं भुवननाथं भुजगाभरणं जगदां हितं भुवनयोनिं प्रणतोऽस्मि भवं तमुपापतिं त्वसितकण्ठम् तृतीयं चैव षष्ठं च गुरुपादे त्रयोदशं चतुर्गुणसमायुक्ता सा कार्या त्वड्डिता ध्रुवा तत्राप्युपोहनं कार्यं च दुष्कलसमन्वितम् अड्डितायाः प्रयोगज्ञैः अन्ते छन्दुं विभूषितं दिग्ले दिग्ले ततश्चैव छन्दुम् अन्ते तथा बुधैः चत्वार्येव तु कार्याणि मध्ये लघ्वक्षराणि तु प्रवरं वरदं प्रणमत सततं गजचर्मपडं मुनिजनसहितं उमया सहितं भुजगवलयिनं प्रणतोऽस्मि शिवं त्रिभुवननमितम् प्रयोज्या त्वड्डिता ह्येवं पूर्वरङ्गे यथार्थतः अतः परं प्रवक्ष्यामि विक्षिप्तायास्तु लक्षणम् तृतीयं चैव षष्ठं च नवमं दशमं तथा गुर्वक्षराणि पादे तु यस्यां विक्षिप्तिका तु सा सर्वे त्रिभिर्गुणैरुक्ताः पादास्तस्या भवन्ति हि त्रिकलं चापि निर्दिष्टम् उपोहनमतः परं दिग्ले दिग्ले पुनः कार्यम् अन्ते छन्दुं प्रयोक्तृभिः लघ्वक्षरैर्विहीनं तु विक्षिप्तोपोहनं भवेत् त्रिपुरान्तकरं बहुलीलम् उमया सहितं बहुरूपं भुजगाभरणं वरदं तं प्रणमामि सदा परमीशम् एवं सर्वा ध्रुवाः कार्या युग्मौजकृतगीतकाः आचार्यबुद्ध्या कर्तव्या पूर्वरङ्गे यथाविधि एवं वः कथितं सम्यक् पूर्वरङ्गं त्रिधा मया किमन्यत् सम्प्रवक्ष्यामि भूयोऽभीष्टं द्विजोत्तमाः इति भारतीये नाट्यशास्त्रे पूर्वरङ्गविधानं नाम 5मो अध्यायः समाप्तः। धन्यवादः।